सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन महात्मा प्रयाणावसरे पिपासाम् अनुभूतवान्। समीपे एव तेन एकः कुटीरः दृष्टः। सः कुटीरः कस्यचित् चर्मकारस्य। महात्मा तम् उपसर्प्य अपृच्छत्, आर्य, किम् अत्र पानाय जलं लभ्येत इति। महात्मानम् उपस्थितं दृष्ट्वा सः चर्मकारः नितरां सन्तुष्टः। सः उत्थाय अन्तः गत्वा जलम् आनीय महात्मने दातुम् उद्यतः। तावता तेन स्वस्य चर्मकारकुलत्वं स्मृतम्। अतः सः अग्रे प्रसारितं हस्तं पृष्ठतः कृतवान्। किं महोदय, किमर्थं जलदाने एवं सङ्कोचः? सः महात्मा पृष्टवान्। तदा चर्मकारः अवदत्, श्रीमन्, अहमस्मि निम्नकुलीयः। मया भवते जलं यद् दीयेत तद् भवेत् पापाय इति। पापपुण्यादिविषये भवतः महती चिन्ता इति हसन् उक्तवान् सः महात्मा। ततः द्वित्राणि पदानि अग्रे निक्षिप्य सः चर्मकारस्य स्कन्धे हस्तं संस्थाप्य अवदत्, महोदय, इदानीं मया भवान् स्पृष्टः, न तु भवता अहम्। तस्मात् यदि पापं प्राप्येत तर्हि तत्तु मया प्राप्येत। अतः इदानीं जलदानेन कापि आपत्तिः। कृपया जलं दीयताम् इति। चर्मकारः तस्मै जलं दत्तवान्। जलं पीत्वा सः महात्मा उक्तवान्, भ्रातः, भगवतः दृष्ट्या सर्वे समानाः। ये तारतम्यम् आचरेयुः ते तु अज्ञानिनः। स्पृश्यास्पृश्य भेदः मानवेन कल्पितः। तत्र श्रद्धा न करणीया। अहम् इदानीं बुभुक्षितः अस्मि अपि। यदि अद्य भवद्गृहे भोजनं प्राप्येत तर्हि वरं स्यात् इति। भवान् मम गृहे भोजनं कर्तुं सज्जः यत्तत्तु मम सौभाग्याय एव इति सहर्षम् उक्त्वा पाकसज्जीकरणाय पत्नीं सूचयितुं सः चर्मकारः अन्तः गतवान्।